नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः षट्पञ्चविंशतितमः श्लोकः अत्राहं पठामि। दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। अथ श्लोकस्य पदच्छेदः। दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीः मुनिः उच्यते। अथ श्लोकस्य अन्वयः। दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः मुनिः स्थितधीः उच्यते। अनन्तरं श्लोकस्य अस्य सारांशश्च अहं वदामि। अस्मिन् श्लोकेऽपि भगवान् कृष्णः अर्जुनं प्रति स्थितप्रज्ञलक्षणमित्थं कथयति। सुखदुःखेषु इच्छारहितः अचञ्चलमनाश्च रागभयक्रोधानि त्यक्तवान् यः मुनिः भवति सः स्थितधीः अचञ्चलबुद्धिः इत्युच्यते। धन्यवादः।